नमस्कारः। अद्य वयं प्रतिपदं संस्कृतम् इत्यस्य पाठस्य अन्तिमं नाम तृतीयं भागं पश्यामः। पाठस्य वाचनं लीना। अहमपि भाषाशास्त्रम् अधीत्य बेंगलुरु इत्यत्र सॉफ्टवेयर क्षेत्रे भारतीय भाषा विश्लेषिका रूपेण कार्यं करोमि। संस्कृतस्य ज्ञानम् आधुनिक भारतीय भाषाणां विश्लेषणे अतीव साहाय्यकरं भवति इति मे अनुभवः। तनुजा। पार्श्वनिवेदनम् इति मे व्यवसायः। संस्कृतश्लोकादीनां पठनेन शब्दोच्चारणस्य उत्तमः अभ्यासः भवति, तेन अभिनये निवेदने च प्रभावः वर्धते। साम्प्रतं कलाक्षेत्रे कार्यरताः अस्मासु केचन भरतमुनेः नाट्यशास्त्रस्य अध्ययनं कुर्वन्ति। समीरः। भारतीयविद्यायाः नाम भारतीयतत्त्वज्ञान योगशास्त्र इतिहास स्थापत्यादिशास्त्राणाम् अध्ययनाय विदेशेष्वपि नैके जनाः उत्सुकाः। तदर्थं काश्चन दूरचित्रवाहिन्यः अपि सन्ति। तत्र संस्कृततज्ज्ञानाम् आवश्यकता वर्तते। मम सुहृद् आशयसम्पादकरूपेण तत्र कार्यरतः। महोदया, अस्माभिः संस्कृतस्य अध्ययनं शालायां कृतं, परन्तस्य अनेन प्रकारेण उपयोजनं भवेदिति अस्माभिः नैव चिन्तितम्। महोदयः, सत्यमेव। लीना। यस्मिन् कस्मिन्नपि क्षेत्रे वयं वृत्त्यर्थं कार्यरताः स्याम, तत्र संस्कृतज्ञानम् अस्मत्कृते विशेषार्हता भवति। इदानीं केचन महत्वपूर्णाः शब्दाः। भाषाविश्लेषक इति पुल्लिङ्गनाम अस्ति। लैंग्वेज एनालिस्ट इति आङ्ग्लभाषया वक्तुं शक्नुमः। भाषायाः ये घटकाः शब्दवाक्यादयः तेषां विश्लेषणं भाषाविश्लेषकः करोति। पार्श्वनिवेदन इति नपुंसकलिङ्गशब्दः। स्वयम् अदृश्यं स्थित्वा कृतं वाचनम् अथवा उद्घोषणं नाम पार्श्वनिवेदनम्। उदाहरणार्थं नाटके रङ्गमञ्चस्य पृष्ठतः स्थित्वा कश्चन रङ्गमञ्चे याः घटनाः भविष्यमाणाः सन्ति तद्विषये संज्ञापनं प्रेक्षकेभ्यः ददाति, सः पार्श्वनिवेदकः अस्ति। आशयसम्पादक इत्यपि पुल्लिङ्गनाम अस्ति। आङ्ग्लभाषया कण्टेण्ट् एडिटर् इति वक्तुं शक्नुमः। लेखकाः यत्किमपि लिखन्ति तस्य आशयदृष्ट्या विश्लेषणं पुनर्रचना तथा च मूल्यांकनम् इति आशयसम्पादकस्य कार्यम्। वृत्ति इति स्त्रीलिङ्गनाम अस्ति। आजीविका इति पर्यायशब्दः तस्य। लाइवलीहुड इति वक्तुं शक्नुमः। स्वस्य उदरभरणस्य कृते यः उद्योगः क्रियते तस्य नाम वृत्तिः। स्थापत्य इति नपुंसकलिङ्गशब्दः। भवननिर्माणस्य शास्त्रं नाम स्थापत्यशास्त्रम्। सिविल इंजीनियरिंग इति वक्तुं शक्नुमः। विशेषार्हता एषः स्त्रीलिङ्गशब्दः। तस्य अर्थः विशेषपात्रता अथवा विशेषयोग्यता इति। केचन प्रश्नाः एवं सन्ति। लीना किम् अधीतवती? लीनया भाषाशास्त्रं लिंग्विस्टिक्स् अधीतमस्ति। सा कुत्र किञ्च कार्यं करोति? सा बेंगलुरु इत्यत्र सॉफ्टवेयर क्षेत्रे भारतीय भाषा विश्लेषिका रूपेण कार्यं करोति इति तया कथितम्। संस्कृतस्य विषये तस्याः कः अनुभवः? तस्याः अनुभवः अस्ति यत् संस्कृतस्य ज्ञानं भारतीय भाषाणां विश्लेषणे सहायकं भवति इति। एतस्य कारणम् एवमस्ति, बह्व्यः आधुनिक भारतीय भाषाः संस्कृतोद्भवाः सन्ति, अतः शब्दानां विषये तथा च वाक्यरचना विषये संस्कृतेन सह एतासां भाषाणां साधर्म्यं विद्यते। अतः यदि संस्कृतस्य ज्ञानम् अस्ति तर्हि एतासां भारतीयभाषाणां ज्ञानं सुलभतया भवति, तासां विश्लेषणे च साहाय्यं भवति।
इदानीं तनुजा स्वस्य विषये कथयति। तनुजायाः व्यवसायः कः अस्ति? सा वदति, पार्श्वनिवेदनम् इति मम व्यवसायः। पार्श्वनिवेदने संस्कृतं कथं साहाय्यकारी भवति तद्विषये तनुजया कथितम्। सा वदति, संस्कृतश्लोकादीनां पठनेन शब्दोच्चारणस्य उत्तमः अभ्यासः भवति, तेन निवेदने अभिनये च प्रभावः वर्धते इति। नाट्यशास्त्रस्य अभ्यासविषये अपि सा कथयति। एतस्य नाट्यशास्त्रस्य कर्ता कः? भरतमुनिः इति नाट्यशास्त्रस्य कर्ता। इदानीं समीरः वदति, विदेशीयाः किमर्थम् उत्सुकाः इति समीरेण कथितम्। तर्हि भारतीयविद्यानाम् अध्ययनार्थं विदेशीयाः उत्सुकाः सन्ति। एताः भारतीयविद्याः काः इत्युक्ते तत्त्वज्ञानं, योगः, इतिहासः, स्थापत्यम् इत्यादयः भारतीयविद्याः सन्ति। विदेशीयजनानां कृते काश्चन संस्कृतदूरचित्रवाहिन्यः अपि सन्ति इति समीरेण कथितम्। तत्र केषाम् आवश्यकता अस्ति इति सः वदति, तर्हि तत्र संस्कृततज्ज्ञानाम् आवश्यकता अस्ति। शालायां यत् संस्कृताध्ययनं कृतं तस्य नैकैः प्रकारैः व्यवहारे उपयोजनं शक्यते इति श्रुत्वा महोदयायाः पुनरेकवारम् आश्चर्यं भवति। अन्ते लीना वदति यत् कार्यक्षेत्रेषु यत्र कुत्रापि वयं कार्यरताः स्मः तत्र अस्माकं संस्कृतज्ञानम् अस्माकं कृते एका विशेषार्हता भवति। अतः छात्राणां विद्याशाखा या कापि भवतु, छात्रैः संस्कृतस्य अध्ययनम् अनिवार्यतया करणीयम् इति पाठस्य अभिप्रायः अस्ति। धन्यवादः। नमो नमः।